सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। नागार्जुनः प्राचीनभारतस्य सुप्रसिद्धः गुरुः। ज्ञानेन महान् अपि सः विरक्तः सन् सामान्यः भिक्षुकः इव अटति स्म। कदाचित् नागार्जुनः कस्यचित् नगरस्य मध्यभागे सञ्चरन् आसीत्। सा राजधानी आसीत्। तस्य राज्यस्य राज्ञी नागार्जुनं प्रति अतीव प्रेमश्रद्धां भक्तिं च धारयति। नागार्जुनः भिक्षां प्राप्तुं राजगृहं गतवान्। सः सर्वदा इव अद्यापि नग्नः आसीत्। तस्य हस्ते काष्ठमयं भिक्षापात्रम् आसीत्। तं दृष्ट्वा राज्ञी, भवान् कृपया एतत् भिक्षापात्रं मह्यं ददातु। अहं भवता दत्तम् उपहारं मत्वा एतत् रक्षामि। अस्य च स्थाने मया भवते अन्यत् भिक्षापात्रं दीयते इति उक्त्वा तस्मै एकं पात्रं दत्तवती। नागार्जुनः तत् स्वीकृतवान्। तत् भिक्षापात्रं सुवर्णनिर्मितम् आसीत्। तस्मिन् बहुमूल्यं रत्नं खचितम् आसीत्। बहुमूल्यं तत् दृष्ट्वा अपि नागार्जुनेन किमपि न उक्तम्। सामान्यतः कोऽपि सन्यासी तथा न आचरति। यदि नागार्जुनस्य स्थाने अन्यः स्यात् तर्हि सः वदेत् यत् अहं सुवर्णं न स्पृशामि इति। परं नागार्जुनः किमपि अनुक्त्वा तत् पात्रं नीतवान्। वस्तुतः नागार्जुनस्य एतादृशः व्यवहारः राज्ञ्यै न अरोचत। सा अचिन्तयत् यत् एतादृशेन भिक्षुना एवं न व्यवहरणीयम् आसीत् इति। यदि नागार्जुनः न स्वीकरोमि इति कथयेत् तर्हि राज्ञी तस्योपरि स्वीकरणाय वारं वारम् आग्रहं कुर्यात्। वस्तुतः तदेव तस्यै रोचते। परं नागार्जुनः तत् नीत्वा प्रस्थितः। सः नगरात् बहिः गतवान्। तत्र कश्चन चोरः तम् अपश्यत्। सः चिन्तितवान् यत् एषः भिक्षुकः एतत् बहुमूल्यं भिक्षापात्रं स्वसमीपे रक्षितुं न समर्थः। कश्चन अवश्यम् अस्य चौर्यं कुर्यात्। अहमेव कुतः न चोरयेयम् इति। अतः सा नागार्जुनस्य अनुसरणं कृतवान्। नागार्जुनः नगरात् बहिः एकस्मिन् पुरातने मठे एकाकी निवसति स्म। सः मठः जीर्णः आसीत्। नागार्जुनः तस्य अन्तः प्रविष्टवान्। सः स्वस्य पृष्ठतः आगच्छतः कस्यचन जनस्य पदशब्दं श्रुतवान्। सः ज्ञातवान् यत् कश्चन चोरः एव एतस्य भिक्षापात्रस्य कृते माम् अनुसरति इति। तदापि सः तूष्णीं मठस्य अन्तः गतवान्। चोरः च बहिः वित्तम् आलम्ब्य स्थितवान्। किञ्चित् कालानन्तरं नागार्जुनः तत् भिक्षापात्रं मठात् बहिः क्षिप्तवान्। एतेन चोरः विस्मितः अभवत्। तस्य बोधपथः एव अवरुद्धः इव अभवत्। कीदृशः अयं जनः बहुमूल्यं सुवर्णपात्रम् एवं निर्वारमोहं बहिः क्षिपति इति सः चिन्तितवान्। तस्य मनसि विचारतरङ्गः उद्भूतः। तत् किमपि निश्चित्य सः प्रकटत् आगत्य मठद्वारे स्थित्वा अवदत्, महात्मन्, किमहम् अन्तः प्रवेष्टुं शक्नोमि? यतः अहम् एकं प्रश्नं प्रष्टुमिच्छामि इति। नागार्जुनः अवदत्, मया पात्रम् एतदर्थं बहिः क्षिप्तं येन भवतः पुनः तदर्थम् अन्तः आगमनस्य कष्टं न भवेत् इति। तदापि भवान् आगन्तुम् इच्छति? अस्तु नाम अन्तः आगच्छतु इति। चोरः अन्तः प्रविष्टवान्। सः अपृच्छत्, एतादृशं बहुमूल्यं वस्तु कथं भवान् बहिः क्षिप्तवान्? भवान् तु एतादृशः साधु अस्ति यत् भवतः अग्रे अहं मिथ्या भक्तुं न शक्नोमि। अहं तु कश्चन चोरः अस्मि इति। नागार्जुनः अवदत्, तत्र चिन्ता मास्तु, सर्वे एव चोराः। भवान्
स्वविचारं विना सङ्कोचं कथयतु इति। चोरः अवदत्, कदाचित् भवादृशं जनं दृष्ट्वा मम मनसि अपि इच्छा भवति यत् एतादृशी स्थितिम् अहमपि प्राप्नुयामिति। परन्तु अहं चोरः अस्मि, अतः एतादृशी स्थितिः मम जीवने भवितुं न अर्हति। तथापि मम आशा प्रार्थना च भवति यत् कस्मिन्नपि दिने अहमपि एतादृशं बहुमूल्यं वस्तुं चेप्तुं शक्नुयाम् इति। भवतः महती कृपा भवेत् यदि भवान् मम उपदेशं कुर्यात्। अहम् अनेकेन साधूनां समीपं गतवान्, ते सर्वे जानन्ति यत् अहं कश्चन चोरः इति, अतः ते एतदेव कथयन्ति यत् प्रथमं मया चौर्यवृत्तिं त्यक्त्वा तत्पश्चात् अहं ध्यानद्वारा सद्भक्तिं प्राप्तुं शक्नुयाम् इति। परन्तु एतत् मया न शक्यम्, अहं चौर्यवृत्तिं त्यक्तुं न समर्थः। वदतु, किं मम कृते कोऽपि ध्यानविधिः नास्ति इति? नागार्जुनः उक्तवान्, यदि कोऽपि कथयति यत् आदौ चौर्यं त्यजतु ततः ध्यानं करोतु इति, तर्हि सः ध्यानस्य विषये किञ्चिदपि न जानाति। ध्यानस्य चौर्यस्य च कोऽपि सम्बन्धः नास्ति। भवान् यत् करोति तत् कुर्वन् भवतु। भवते च अहम् एकं विधिं ददामि, भवान् तस्य प्रयोगं करोतु इति। तदा चोरः वदत्, एवं वा? तर्हि कृपया तं विधिं शीघ्रं कथयतु इति। नागार्जुनः अवदत्, भवान् सर्वदा पूर्णतया जागृतः तिष्ठतु। तदा चौर्यं कर्तुं गच्छति तदा अपि तद्विषये जागरूकः तिष्ठतु, बोधपूर्णः तिष्ठतु। यदा कस्यापि गृहस्य भित्तौ सन्धिनिर्माणं कुर्वन् भवति तदा अपि भवान् जानीयात् यत् अहं सन्धिं करोमि इति। पूर्णं बोधम् अवलम्बताम्। यदा कोशात् किमपि निष्कासयति तदापि बोधेन निष्कासयतु। भवान् यत् कार्यं करोति तत् सर्वमपि एवमेव बोधपूर्वकं करोतु। 15 दिनानि यावत् एवम् आचार्यं ततः परं मम समीपम् आगच्छतु। परन्तु यदि अस्य विधेः अभ्यासं कर्तुं न शक्नुयात् तर्हि पुनः न गन्तव्यम् इति। तदैव अस्तु इति उक्त्वा चोरः ततः निर्गतः। परन्तु तृतीये दिने एव प्रत्यागतः सः नागार्जुनः अवदत्, 15 दिनात्मकं समयः अत्यधिकः, अहं तु अद्यैव प्रत्यागतः। भवान् अतीव चतुरः जनः प्रतीयते। भवता एतादृशः विधिः उपदिष्टः यत् मम वृत्तिसम्पादनम् अपि दुष्करं जातं। पूर्णबोधसहितः अहं चौर्यं कर्तुं न शक्नोमि। विगतासु 3 रात्रिषु अपि अहं राजगृहं गतवान्, तत्र कोशपर्यन्तं प्राप्य तस्य उद्घाटनम् अपि कृतवान्। मम पुरतः बहुमूल्यानि हीरानि रत्नानि च आसन्, परन्तु अहं तदा पूर्णरूपेण जागरितः अभवम्। जागरणे सति अहं बुद्धस्य मूर्तिः इव अभवम्। किमपि कर्तुं शक्तः न अभवम्। मम हस्तौ स्पन्दितम् अपि असमर्थौ जातौ। सम्पूर्णः कोशोऽपि व्यर्थः अभासत। 3 रात्रिभ्यः अहं पुनः पुनः राजगृहं गत्वापि रिक्तहस्तैव प्रत्यागतः। अधुना बोधम् अपि न पारयामि यत् अहं किं कुर्याम् इति। भवता तु उक्तं यत् अस्मिन् विधौ वृत्तित्यागस्य नियमः नास्ति इति, परन्तु एवं प्रतीयते यत् विधौ एव एवंविधा काचन अन्तर्निहिता प्रक्रिया विद्यते यत् इति। नागार्जुनः अवदत्, मम सविधेः पुनः नागन्तव्यम्। अधुना निर्णयः भवता करणीयः। यदि चौर्यमेव कर्तुं वाञ्छति तर्हि ध्यानं विस्मरतु, यदि च ध्यानं वाञ्छति तर्हि चौर्यं विस्मरतु। निर्णयः भवदधीनः इति। चोरेण उक्तं, भवता अहं महती धर्मसङ्कटे पातितः। एषु 3 दिनेषु ज्ञातवान् यत् अहं जीवितः अस्मि। यदा राजगृहात् विना चौर्यं प्रत्यागतः तदा प्रथमवारं जीवने अहम् अनुभूतवान् यत् अहं सम्राट् अस्मि, न तु चोरः इति। एतानि 3 दिनानि एवम् अनन्तरपूर्णानि आसन् यत् इदानीम् अहं ध्यानं त्यक्तुं न शक्नोमि। भवता मयि महती चतुरता दर्शिता। सम्प्रति भवान् मह्यं दीक्षां ददातु, मां स्वस्य शिष्यं करोतु इति। उचितेन तादात्म्यं चौर्यं तच्चनेन तदात्म्यानं ध्याने पर्यवसितं भवति। तस्मात् मया उक्तं सर्वे चोराः इति। ध्यानं चौर्यं नाशयति, तेन जीवः सम्राट् भवति, स्वराट् भवति।
सः एव आनन्दः इति उक्त्वा नागार्जुनः मौनम् आश्रितवान्।